ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अस्य श्रीराहुकवचस्तोत्रमहामन्त्रस्य चन्द्रऋषिः, अनुष्टुप्छन्दः, राहुर्देवता, नीं बीजं, ह्रीं शक्तिः, कां कीलकं, मम राहुग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं। राहुं चतुर्भुजं चर्मशूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा।